कर्तुं शक्नोति इति आचार्यः वदति। धृति इत्युक्ते कः अर्थः? स्थिरता। एककार्यं स्वीकरोति, अद्य संस्कृतं पठामि इति निश्चयं कृतवान्, बहुव्रतं सर्वं कृतवन्तः, संस्कृतमेव वदामि, यदा बहिः पादं स्थापयामः इङ्ग्लिश् आगच्छति। अनन्तरं किम्? तदेव धृति न, धृति तस्य एकः लघु स्वभावः, एकः दृढता कार्ये। अहम् एतत् करोमि इति वयं ह्यः उक्तवन्तः स्वामी विवेकानन्दस्य विषये। विवेकानन्दः अत्र आगतवान्, अमेरिकाम् आगतवान्। विवेकानन्दं परितः विद्यमान परिसरस्य परिवर्तनं कृतवान्। परिसर अनुसृतं, वातावरण अनुसृतं विवेकानन्दः न परिवर्तितः। अवगतम्? अस्माकं तस्य भेदः। वयम् अस्माभिः चिन्तने धृति इत्युक्ते तदेव, मम अनुसृतम्, अहङ्कारः न सः, मम अनुसृतम्, अहं सत्यम् इति विश्वासं करोमि, मम अनुभवः एषः चेत् मम अनुसृतं मां परितः परिवर्तयति। वयं किं कुर्मः? धृति नास्ति चेत् तस्य नष्टं भवति। धृति, क्षमा, वयं सर्वे जानीमः, क्षमा क्षमा गुणमेव, क्षमा, सर्वकार्ये क्षमा, धृति क्षमा। अनन्तरं दमः, दमः अस्माकम् इन्द्रियाणां निग्रहः। धृति क्षमा दम अस्तेयम्, अस्तेयम् अन्यस्य वस्तु न स्वीकरोतु, तदेव स्थेयः इत्युक्ते अन्यस्य वस्तु स्वीकरणं, चौर्यं न करणीयं, तदेव अस्तेयं। धृति क्षमा दमः अस्तेयं। शौचं शुद्धि, शौचम् इत्युक्ते इन्द्रियनिग्रहं, दमः इत्युक्ते मनोनियन्त्रणम्, अत्र इन्द्रियनिग्रहं, पञ्च इन्द्रियाणां निग्रहः, नियन्त्रणम्। अनन्तरं धृति क्षमा दमोस्तेयं शौचम् इन्द्रियनिग्रहं। धीः बुद्धि, विद्या ज्ञानं, सत्यं जानीमः, सत्यम्, अक्रोधं, क्रोधं नास्ति इति स्थितिः। एतस्य व्याख्यानं करणीयं चेत् बहु समयः आवश्यकः। वयं 10 दिनानि एकैकं स्वीकृत्य वयं चर्चां कर्तुं शक्नुमः, किन्तु अहं चिन्तयामि वयं स्वयमेव चिन्तयामः। धृति क्षमा दमः अस्तेयं शौचम् इन्द्रियनिग्रहं धीः विद्या सत्यम् अक्रोधं। संशयः अस्ति चेत् अस्माकं ग्रन्थान् स्वीकृत्य पश्यतु, उपनिषत् मध्ये पुराणेषु एकैकगुणस्य विवरणं करोति। एकचिन्तनं सम्पूर्णमेकं पुराणं लिखति, सम्पूर्ण एकपुराणे धृतिः अस्ति इति कारणेन, अथवा धैर्यमस्ति इति कारणेन, सत्यस्य पालनम्, एकैकं कार्यं करोति। तादृशं वयम् एतत् 10 लक्षणानि जीवने किञ्चित् अनुष्ठानं कुर्मः चेत् वयं किञ्चित् अवगन्तुं शक्नुमः, किं कः धर्मः। तदेव गीतायाः प्रथमपदमस्ति। क्षेत्रम् इति अस्ति अग्रिमं पदं, धर्मक्षेत्रं। क्षेत्रम् इत्युक्ते कः अर्थः? सामान्यरीत्या फील्ड् इति अर्थः अस्ति क्षेत्रं। किमर्थं क्षेत्रम् इति वदति फील्ड्? तत्र किमपि बीजं स्थापयति चेत् तत्र वर्धनं भवति। आसन्दम् एतत् क्षेत्रम् इति वदति वा? न, एतस्य क्षेत्रम् इति नाम नास्ति। क्षेत्रम् इत्युक्ते क्षेत्रे किमपि भवान् स्थापयतु, तत्र अङ्कुरः भवति, सस्यं भवति, वृक्षः भवति, फलानि भवन्ति, तस्य नाम एव क्षेत्रम्। भगवद्गीतायाम् एतस्य शरीरस्य अपि क्षेत्रम् इति वदति, क्षेत्रमित्यभिधीयते इति गीतायाम् अस्ति। किमर्थं क्षेत्रम् इति वदति एतस्य शरीरस्य? अत्र किमपि बीजं स्थापयामः चेत् वृक्षः आगच्छति, आगच्छति किल? किं बीजम्? एकं चिन्तनं, भवान् किमपि एकं चिन्तनं स्थापयतु, उत्तमचिन्तनं स्थापयतु, उत्तमपुष्पाणि भवन्ति। भवान् दुश्चिन्तां स्थापयतु, रावणः आगच्छति, कुम्भकर्णः आगच्छति, अथवा अन्य जनाः आगच्छन्ति। उत्तम बालकः उत्तमचिन्तनं नामस्मरणं करणीयमिति स्थापितवान्, प्रह्लादः आगतः, असुरकुले उत्पन्नः। तदेव वदति यत्र कुत्रापि भवतु, कुलस्य महिमा न तत्र, यत्र कुत्रापि भवितुं शक्नोति। भवान् कानि
तदनुसृतं भवतः सृष्टिः भवति। बहूनि उदाहरणानि वयम् एतत् प्राप्तुं शक्नुमः। तस्मादेव वयं वदामः बाल्यकाले बालकानां मनसि उत्तमानि चिन्तनानि दातव्यानि इति। न चेत् तस्य बहु प्रकटीकरणं भवति अग्रे। इदानीं वयं न अवगच्छामः। भवन्तः श्रुतवन्तः स्युः, मैकेलाञ्जेलो अस्ति किल, तस्य एका प्रसिद्धकथा अस्ति। ह्यः अत्र नाटकं दृष्टवान् नाटककथा न, अन्य एका कथा अस्ति। सः एकवारम् उत्तमचित्रकारः, एकवारं सः जीवने इष्टवान् अतिसुन्दरस्य एकस्य बालकस्य चित्रं लेखनीयं। मुखं दृष्ट्वा तादृशवात्सल्यं भवेत्। वयं चेत् कृष्णः इति वदामः, तस्य मनसि येषु लघु येषुः अस्ति, तस्य बाल्यकालं, तस्य चित्रं लेखनीयम् इति महती इच्छा भवति। सर्वदा चित्रकाराः किं कुर्वन्ति, चित्रं लेखनीयं चेत् मॉडल पश्यति किल, कुत्रापि तावत् पर्यन्तं तादृश सृष्टिः नास्ति। किं करणीयम् इति सः सर्वत्र अटन् सः अन्ततो गत्वा एकं सुन्दरं बालकं दृष्टवान्। गृहे सः तस्य मनसि कीदृश भावाः आसन्, सर्वविध भावाः तस्य मुखे सन्ति। सः तस्य चित्रं लिखितवान्, विश्वप्रसिद्धं चित्रम् अभवत्। इदानीमपि तत् बहु प्रसिद्धम्। एवं बहुकालः जातः, बहूनि वर्षाणि अतीतानि। 20, 25, 30 वर्षानन्तरं सः चिन्तितवान्, लोके अत्यन्तं दुष्टस्य एकचित्रं लेखनीयम्। अत्यन्तं मूर्खः एकः। कुत्र भवति एतादृशमूर्खः? आश्रमे भवति वा? न, यत्र जैल् भवति, कारागृहं भवति, तादृश एकैककारागृहम् अटित्वा सः दृष्टवान्। तस्य सन्तृप्तिः न भवति। अन्ततो गत्वा सः एकं दृष्टवान्, कीदृशं वैरूप्यं सः इष्टवान्, तद् सर्वं